Namaste, dear readers. Happy Vamana Jayanti. On this auspicious day, we will be chanting the Vamana Stotra from Padma Purana, which was sung by Aditi, the mother of all gods like Indra and others. Aditi Ruvacha Namaste Deva Devesha Sarvavyapin Janardana Sattvadi Bhedena लोकव्यापारकारिणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्यशीलिने मङ्गलात्मने यस्यावताररूपाणि ह्यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामि इष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवस्त्यक्तसङ्गानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितं यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितं यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनो प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् ब्रह्माद्या अपि ये देवाः यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकम् हृत्पद्मनिलयो अज्ञानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणम् यन्मुखाद् ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनि तथैव ऊरुतो वैश्यः पद्भ्यां शूद्रो अजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरृतिश्चैव वरुणस्त्वं दिवाकरः देवाश्च स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वाः नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुक्षालितस्तनी अनुग्राह्यास्मि देवेश हरे सर्वाधिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूत परेश्वर तवाज्ञातं किमस्तीह किं मां मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतान्न हन्तुमिच्छामि मत्सुतादिति जायतः तान् अहत्वा श्रियं देहि मत्सुतानाम् उवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिम्
उपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः। श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्वपि वात्सल्यशालिनी। त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनं सम्पन् न हीयन्ते कदाचन। अन्ते मत्पदमाप्नोति यद्विष्णोः परमं शुभम्। इति श्रीपद्मपुराणे अदितिप्रोक्तं श्रीवामनस्तोत्रम्। The Palashruti says, Lord Vishnu grants this boon to Aditi. Whoever recites this stotra, for them they will not lose their offsprings, wealth and resources. And in the end they will attain the abode of Lord Vishnu, which is the supreme auspicious abode. Thank you for listening.